अथ श्री महाकाल स्तोत्रम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्द तेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्द तेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्द तेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल महाकाल। महाकाल नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्द तेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्दतेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्। ॐ महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन् महाकाल नमोऽस्तु ते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तमोपहन महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं सर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेवाय वै नमः। भीमाय च नमस्तुभ्यं ईशानाय नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः। सद्योजात नमस्तुभ्यं शुक्लवर्ण नमो नमः। अधः कालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नील एवं नमोऽस्तु ते। पवनाय नमस्तुभ्यं हुतासन नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोऽस्तु ते। रुद्ररूप नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नमः स्थावरजङ्गमाभ्यां शाश्वताय नमो नमः। हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः। अनाद्यन्तमहाकाल निर्गुणाय नमो नमः। प्रसीद मे नमो नित्यं मेघवर्ण नमोऽस्तु ते। प्रसीद मे महेशान दिग्वासाय नमो नमः। ॐ ह्रीं मायास्वरूपाय सच्चिदानन्द तेजसे स्वाहा सम्पूर्णमन्त्राय सोऽहं हंसाय ते नमः। इत्येवं देवदेवस्य महाकालस्य भैरवी कीर्तितं पूजनं सम्यक् साधकानां सुखावहम्।